ನಮಸ್ಕಾರ ನನ್ನೆಲ್ಲ ಅಧ್ಯಾತ್ಮ ಬಂಧುಗಳಿಗೆ ಶುಭ ಸೋಮವಾರ. ಇವತ್ತು ವಿಶೇಷವಾದಂಥ ಆಷಾಢ ಮಾಸದ ಮೊದಲನೆಯ ಸೋಮವಾರ. ಇವತ್ತು ಶಿವ ಪೂಜೆಗೆ ವಿಶೇಷವಾದಂಥ ಪ್ರಾಧಾನ್ಯತೆಯನ್ನು ನೀಡುವಂಥದ್ದು. ಹಾಗಾಗಿ ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಇವತ್ತು ಶಿವರ ಒಂದು ದ್ವಾದಶನಾಮ ಸ್ತೋತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡ್ತಾ ಇದ್ದೀನಿ. ಇದನ್ನು ರುದ್ರ ದ್ವಾದಶನಾಮ ಅಂತ ಕೂಡ ಕರೆಯುವಂಥದ್ದು. ಹಾಗಾಗಿ ಬನ್ನಿ, ಮಹಾದೇವನ ವಿಶೇಷವಾದಂಥ ದ್ವಾದಶನಾಮಗಳನ್ನು ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾ, ಪಾರಾಯಣವನ್ನು ಮಾಡ್ತಾ ಆ ಪರಮೇಶ್ವರನ ಅನುಗ್ರಹವನ್ನು ಪಡ್ಕೊಳ್ಳೋಣ. ನಿಮ್ಮ ಕಷ್ಟಗಳು, ಕಾರ್ಪಣ್ಯಗಳು, ದುಃಖ ದಾರಿದ್ರ್ಯಗಳು ಎಲ್ಲವೂ ಕೂಡ ಸುಟ್ಟು ಭಸ್ಮವಾಗಲಿ ಅಂತ ಹೇಳಿ ಪರಮೇಶ್ವರನಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾ ಈ ಒಂದು ಶ್ಲೋಕ ಪಾರಣವನ್ನು ಶುರು ಮಾಡ್ತಾ ಇದ್ದೀನಿ. ಬನ್ನಿ, ನನ್ನ ಜೊತೆ ನೀವು ಶ್ಲೋಕ ಪಾರಣವನ್ನು ಮಾಡಬೇಕು ಅಂದರೆ ಡಿಸ್ಕ್ರಿಪ್ಷನಲ್ಲಿ ಶ್ಲೋಕವನ್ನು ಕೊಟ್ಟಿರ್ತೀನಿ, ತಾವು ಒಮ್ಮೆ ಚೆಕ್ ಮಾಡಿ ನನ್ನ ಜೊತೆ ಪಾರಣವನ್ನು ಮಾಡಬಹುದು. ಪ್ರಥಮಂ ತು ಮಹಾದೇವಂ ದ್ವಿತೀಯಂ ತು ಮಹೇಶ್ವರಂ ತೃತೀಯಂ ಶಂಕರಂ ಪ್ರೋಕ್ತಂ ಚತುರ್ಥಂ ವೃಷಭಧ್ವಜಂ ಪಂಚಮಂ ಕೃತ್ತಿವಾಸಂ ಚ ಷಷ್ಠಂ ಕಾಮಾಂಗನಾಶನಂ ಸಪ್ತಮಂ ದೇವದೇವೇಶಂ ಶ್ರೀಕಂಠಂ ಚಾಷ್ಟಮಂ ತಥಾ ನವಮಂ ತು ಹರಂ ದೇವಂ ದಶಮಂ ಪಾರ್ವತೀಪತಿಂ ರುದ್ರಮೇಕಾದಶಂ ಪ್ರೋಕ್ತಂ ದ್ವಾದಶಂ ಶಿವಮುಚ್ಯತೆ. ಏತದ್ವಾದಶನಾಮಾನಿ ತ್ರಿಸಂಧ್ಯಂ ಯಃ ಪಠೇನ್ನರಃ ಗೋಘ್ನಶ್ಚೈವ ಕೃತಘ್ನಶ್ಚ ಭ್ರೂಣಃ ಗುರುತಲ್ಪಗಃ. ಪ್ರಥಮಂ ತು ಮಹಾದೇವಂ ದ್ವಿತೀಯಂ ತು ಮಹೇಶ್ವರಂ ತೃತೀಯಂ ಶಂಕರಂ ಪ್ರೋಕ್ತಂ ಚತುರ್ಥಂ ವೃಷಭಧ್ವಜಂ ಪಂಚಮಂ ಕೃತ್ತಿವಾಸಂ ಚ ಷಷ್ಠಂ ಕಾಮಾಂಗನಾಶನಂ ಸಪ್ತಮಂ ದೇವದೇವೇಶಂ ಶ್ರೀಕಂಠಂ ಚಾಷ್ಟಮಂ ತಥಾ ನವಮಂ ತು ಹರಂ ದೇವಂ ದಶಮಂ ಪಾರ್ವತೀಪತಿಂ ರುದ್ರಮೇಕಾದಶಂ ಪ್ರೋಕ್ತಂ ದ್ವಾದಶಂ ಶಿವಮುಚ್ಯತೆ. ಏತದ್ವಾದಶನಾಮಾನಿ ತ್ರಿಸಂಧ್ಯಂ ಯಃ ಪಠೇನ್ನರಃ ಗೋಘ್ನಶ್ಚೈವ ಕೃತಘ್ನಶ್ಚ ಭ್ರೂಣಃ ಗುರುತಲ್ಪಗಃ. ಪ್ರಥಮಂ ತು ಮಹಾದೇವಂ ದ್ವಿತೀಯಂ ತು ಮಹೇಶ್ವರಂ ತೃತೀಯಂ ಶಂಕರಂ ಪ್ರೋಕ್ತಂ ಚತುರ್ಥಂ ವೃಷಭಧ್ವಜಂ ಪಂಚಮಂ ಕೃತ್ತಿವಾಸಂ ಚ ಷಷ್ಠಂ ಕಾಮಾಂಗನಾಶನಂ ಸಪ್ತಮಂ ದೇವದೇವೇಶಂ ಶ್ರೀಕಂಠಂ ಚಾಷ್ಟಮಂ ತಥಾ ನವಮಂ ತು ಹರಂ ದೇವಂ ದಶಮಂ ಪಾರ್ವತೀಪತಿಂ ರುದ್ರಮೇಕಾದಶಂ ಪ್ರೋಕ್ತಂ ದ್ವಾದಶಂ ಶಿವಮುಚ್ಯತೆ. ಏತದ್ವಾದಶನಾಮಾನಿ ತ್ರಿಸಂಧ್ಯಂ ಯಃ ಪಠೇನ್ನರಃ ಗೋಘ್ನಶ್ಚೈವ ಕೃತಘ್ನಶ್ಚ ಭ್ರೂಣಃ ಗುರುತಲ್ಪಗಃ. ಪ್ರಥಮಂ ತು ಮಹಾದೇವಂ ದ್ವಿತೀಯಂ ತು ಮಹೇಶ್ವರಂ ತೃತೀಯಂ ಶಂಕರಂ ಪ್ರೋಕ್ತಂ ಚತುರ್ಥಂ ವೃಷಭಧ್ವಜಂ ಪಂಚಮಂ ಕೃತ್ತಿವಾಸಂ ಚ ಷಷ್ಠಂ ಕಾಮಾಂಗನಾಶನಂ ಸಪ್ತಮಂ ದೇವದೇವೇಶಂ ಶ್ರೀಕಂಠಂ ಚಾಷ್ಟಮಂ ತಥಾ ನವಮಂ ತು ಹರಂ ದೇವಂ ದಶಮಂ ಪಾರ್ವತೀಪತಿಂ ರುದ್ರಮೇಕಾದಶಂ ಪ್ರೋಕ್ತಂ ದ್ವಾದಶಂ ಶಿವಮುಚ್ಯತೆ. ಏತದ್ವಾದಶನಾಮಾನಿ ತ್ರಿಸಂಧ್ಯಂ ಯಃ ಪಠೇನ್ನರಃ ಗೋಘ್ನಶ್ಚೈವ ಕೃತಘ್ನಶ್ಚ ಭ್ರೂಣಃ ಗುರುತಲ್ಪಗಃ. ಪ್ರಥಮಂ ತು ಮಹಾದೇವಂ ದ್ವಿತೀಯಂ ತು ಮಹೇಶ್ವರಂ ತೃತೀಯಂ ಶಂಕರಂ ಪ್ರೋಕ್ತಂ ಚತುರ್ಥಂ ವೃಷಭಧ್ವಜಂ ಪಂಚಮಂ ಕೃತ್ತಿವಾಸಂ ಚ ಷಷ್ಠಂ ಕಾಮಾಂಗನಾಶನಂ ಸಪ್ತಮಂ ದೇವದೇವೇಶಂ ಶ್ರೀಕಂಠಂ ಚಾಷ್ಟಮಂ ತಥಾ ನವಮಂ ತು ಹರಂ ದೇವಂ ದಶಮಂ ಪಾರ್ವತೀಪತಿಂ ರುದ್ರಮೇಕಾದಶಂ ಪ್ರೋಕ್ತಂ ದ್ವಾದಶಂ ಶಿವಮುಚ್ಯತೆ. ಏತದ್ವಾದಶನಾಮಾನಿ ತ್ರಿಸಂಧ್ಯಂ ಯಃ ಪಠೇನ್ನರಃ ಗೋಘ್ನಶ್ಚೈವ ಕೃತಘ್ನಶ್ಚ ಭ್ರೂಣಃ ಗುರುತಲ್ಪಗಃ. ಪ್ರಥಮಂ ತು ಮಹಾದೇವಂ ದ್ವಿತೀಯಂ ತು ಮಹೇಶ್ವರಂ ತೃತೀಯಂ ಶಂಕರಂ ಪ್ರೋಕ್ತಂ ಚತುರ್ಥಂ ವೃಷಭಧ್ವಜಂ ಪಂಚಮಂ ಕೃತ್ತಿವಾಸಂ ಚ ಷಷ್ಠಂ ಕಾಮಾಂಗನಾಶನಂ ಸಪ್ತಮಂ ದೇವದೇವೇಶಂ ಶ್ರೀಕಂಠಂ ಚಾಷ್ಟಮಂ ತಥಾ ನವಮಂ ತು ಹರಂ ದೇವಂ ದಶಮಂ ಪಾರ್ವತೀಪತಿಂ ರುದ್ರಮೇಕಾದಶಂ ಪ್ರೋಕ್ತಂ. प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं। प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं। प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः। प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शङ्करं प्रोक्तं चतुर्थं वृषभध्वजं पञ्चमं कृत्तिवासं च षष्ठं कामाङ्गनाशनं सप्तमं देवदेवेशं श्रीकण्ठं चाष्टमं तथा नवमं तु हरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते। एतद्द्वादशनामानि त्रिसन्ध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः।